प्रसज्येत। अत्यन्तम् अनुपन्न आचार्य ऐकात्म्यादेव इदं संसिद्ध्यते। एवं संभवति। एवं तद्वत् इहापि जगत्क्षोभः प्रजायते आसां विज्ञातमात्रेण सन्ति पञ्चदश नित्या तद्वत् भविष्यति कि चतुर्वेदविदेयम्। चतुर्वेदाः वेदाः चत्वारि सन्ति इति या जानाति तस्मै दानं देयम्। तो अद्य यया विज्ञातया केवलं विज्ञानमात्रम् एव षोडशनित्यानाम् अविधानानि एव तावत् अविधानान् ज्ञात्वा एव चमत्कार जगत्क्षोभः न भवति। येषाम् अनुष्ठानप्रकारं ज्ञात्वापि जगत्क्षोभः न भवति, किन्तु येषां रहस्यम् अर्थात चमत्कार पदवीं प्रापितया अत्र भोक्तृभोग्यविभागेन ये तेषां षोडशगुणानां भोक्तृभोग्यविभागं यः जानाति और तद्वत् चमत्कार पदवीं प्रापितया स्वात्मा भेदेन अभ्युपगमगत परंपरया अभ्युपगमगत्वात् येन अधिगम्यन्ते तेषां तया रीत्या जगत्क्षोभः प्रजायते। जगत्क्षोभा नाम जगति अत्यंत मिथ्यात्व निश्चयदार्ढ्यं नित्या व्यतिरिक्तेषु तत्र माया तद्कार्येषु अत्यंत मिथ्यात्व निश्चयदार्ढ्यं भवति, तेन जगत्क्षोभः प्रजायते। यद्वा सृष्टिन्मेष विवेक्षया जगत्क्षोभः भवति सृष्टिन्मेषः। जगत्क्षोभः प्रजायते जगतः निर्माणम् एवं भवति। ये तस्य वा एतस्मादात्मन आकाशः सम्भूता आकाशाद् वायु वायुरग्नि अग्निराप अभ्य पृथिवी और पृथिव्याः तत्र औषधयः। ओषधयः। तो तत्र एक द्वि त्रि चतुः इति गुणवृत्या अगे टिप्पण्यां लिखति आकाशानिल समार्चिषः सप्तार्चिः सनिरा अवनिभेदतः एकैक गुणबुद्ध्या तु इति संख्यात्वमागत विमर्शरूपिणी नित्या षोडशी परिकीर्तिता। षोडशी नित्या विमर्शरूपिणी भवति और एकैका नित्या आकाशादीनां एक द्वि त्रि चतुः पञ्च इति गुणान् आहत्य पञ्चदश तिथि संख्यात्वम् आगता। षोडशी विमर्शरूपिणी गता सा षोडश भेदैस्त्रिपुरा परमेश्वरी। तो एकः स्वकीयं स्वात्मा रूपेण षोडशी, द्वितीयः तत्तत् संसर्गोपाधि भेदेन षोडशी पंचदश एवं आहत्य षोडश रूपतां प्राप्ता, अतएव षोडशी इति नामधेया त्रिपुरा परमेश्वरी भवति इति वाक्यशेषः। सुन्दर्यादि महापूर्यं विचित्रान्तं समन्ततः। सुन्दरी इति प्रथमः कामेश्वरी त्रिपुर सुंदरी इति आहत्य महात्रिपुर सुंदरीम् आरभ्य विचित्रा अत्र विचित्रा चित्रा पर्यन्तम् आसमन्ततः प्रतिपत् प्रभृता देव्या पौर्णमास्यान्तिका क्रमात्। तत्र एतेषां क्रमे अस्मदादीनां ये कर्पात्रस्वामिचरणानां अन्वयानां क्रमे कश्चित् भेदः वर्तते। तत् प्रथमा भवति कामेश्वरी, द्वितीया भगमालिनी, तृतीया नित्यक्लिन्ना, चतुर्थी भेरुंडा, पंचमी वह्निवासिनी, सप्तमी महावज्रेश्वरी। एवं सप्तमी कामेश्वरी भगमालिनी नित्यक्लिन्ना भेरुंडा वह्निवासिनी और भवती पंचमी वह्निवासिनी और महावज्रेश्वरी षष्ठी, सप्तमी शिवदूती, अष्टमी भवती त्वरिता। किन्तु एतेषां मते प्रथमा महात्रिपुरसुन्दरी भवति। अनेन एकैकं तत्र व्यवधानं भवति। यत्र प्रथमा त्रिपुरसुन्दरी तो कामेश्वरी द्वितीया वर्तते। तो एभ्यः जपकालेपि ये षोडशी उपासकाः सन्ति दाक्षिणात्याः तेभ्यः आदौ श्रीबीजं नियुज्यते, तदनन्तरं ककारादि वर्णानां जपः क्रियते। अस्मदादीनां तु प्रथमः ककारम् आरभ्य तृतीयकूटस्य अन्तिमहिल्लेखापर्यन्तं जप्त्वा पश्चात् रमाबीजं प्रयुज्यते। प्रतिपद प्रभृतादिभ्यः पौर्णमास्यान्तिका क्रमात् एकैकां पूजयेद्यो हि सहि ससौभाग्यं परं लभेत्। तो एकैकं पूजा तत्र आहत्य तो भवति पंचदशी मंत्रे पंचदशानां समाहारः जायते। यः पृथक् पृथक् एकैकां पूजयति एकैकस्य पृथक् एव तन्त्रराजतन्त्र आगमे यद्वा नित्या तंत्र इति नामधेये आगमग्रन्थे एकैकायाः नित्यायाः पृथक् पृथक् बहु विस्तरः आकरः विस्तरः।
सो एकैकां पूजयेत् इत्यस्य अर्थः एकैकं कृत्वा सर्वान् पूजयेत् अथवा एकैकां पूजयेत् यत एकं एक एव नित्यामपि पूजयेत् चेत् तेनापि महत् सौभाग्यं प्राप्यते। शक्त्या शक्तिं विनिर्भिद्य भूयो वह्निपुरेण ते सम्पुटीकृत्य सर्वोर्ध्वां शक्तिं विस्तारयेदतः तथैव वह्निचक्रेण तामैवोर्ध्वं विभेदयेत् इति श्रीचक्रनिर्माण अत्र विधिः अग्रे वक्ष्यति। तत्र क्षोभः प्रजायते इत्यस्य अर्थः अर्थरत्नावलीकारेण किं कृतं तत्र क्षोभः प्रजायते शृणु देवी चमत्कारपदवीं प्राप्य जगतः षट्त्रिंशत् तत्त्वात्मकः समुदायरूपस्य क्षोभः जायते। तस्य क्षोभः भवति सृक्षोन्मेषः। क्षोभः स्पन्दशास्त्रमते क्षोभः भवति सृष्टिः। यत्र क्षोभः प्रलीयेत तदा तत्परमं पदम्। अत्र क्षोभः नाम सृष्टि अर्थात सृष्ट्यादि उन्मेषः। यदि सृष्टिः तर्हि स्थितिरपि भविष्यति, यदि स्थितिर्भवति तर्हि संहारश्च भविष्यति। यदि संहारः सृष्टिरेव नास्ति तर्हि संहारः अपि नास्ति। तत्र इत्येव क्षोभस्य प्रविलयः। अयं भावः महादेवतायाम् अस्यां हृदये अवस्थिताया अहंता सम्रूढायां दिव्यात्मा साधको भवति। यथा सर्वाणि यत् प्रयन्नविसं विशन्ति। क्षोभस्य किं क्षोभः नाम यत्र सर्वेषां यत्र क्षोभः प्रलीयेत तेषां विज्ञानमात्रेण क्षोभः जायते। षट्त्रिंशत् तत्त्वात्मकस्य जगतः क्षोभः जायते। तदनन्तरं क्षोभः यत्र प्रलीयते क्षोभस्य प्रलयः भवति यदानीम् अहन्ता सम्रूढायां साधकः अहन्तायां सम्रूढः अहमर्थे निष्ठितः भवति तदानीं साधकः दिव्यात्मा भवति, दिव्या ऐक्यं प्राप्नोति। देवतादर्शने तथा दृष्टुविकारो भवति तद्वत् साधकदर्शनेन जगत इति। यथा दृष्टुर्विकारः देवतादर्शने यथा दृष्टुर्विकारः भवति। दृष्टुर्विकारः तत् दृग् प्रमात्रप्रमाणप्रमेयकूटौ अन्तर्भावः भवति। तद्वत् साधकदर्शनेन जगदिति। जगतः किं भवति विकारः। विकारः नाम अत्र जगतः प्रवृत्तिर्भवति, विस्तारः भवति, परिणामः भवति। अथवा विज्ञातुः फलम् आह जगतः षट्त्रिंशत् तत्त्वमयस्य स्थूलसूक्ष्मयोर्देहस्य तद्वारेण विश्वस्य क्षोभो विगलत स्वरूपतया वैवश्यम्। यद् विगलत स्वरूपतया तत्र यदि स्थूलस्य षट्त्रिंशत् तत्त्वमयस्य स्थूलसूक्ष्मादेर्देहस्य तत्र स्थूलं भवति पंचभूतात्मकं। तद्वत् पंचभूतान् और पंचतन्मात्रा ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि अंतःकरण त्रितयम् और प्रकृति पुरुषान्नाहत्य भवति सूक्ष्म शरीरम्। तो एतेषां सर्वेषां मायाधस्तनीयानां विद्यायां यत् प्रविलयः भवति स्थूलसूक्ष्मादेर्देहस्य तद्वारेण विश्वस्य क्षोभः अर्थात् विगलत स्वरूपतया वैवश्यं जायते। विगलत स्वरूपः तत्र यथा साधारणतया विश्वस्य प्रसरः भवति शिवादि धरण्यन्तस्य तस्य स्वस्वरूपस्तत्र विगलत स्वरूपतया वैवश्यम् अर्थात् हठात् एव हठपाकेन तस्य क्षोभः प्रविलापनं भवति अहमर्थे इत्येव विज्ञानम्। विज्ञातुः फलं तत्र क्षोभः जगत्क्षोभः प्रजायते अर्थात् क्षोभो हि नाम साधारणतया यत् सृष्टिर्भवति तस्य साधारणी सृष्टेः स्थूलसूक्ष्मकारणतिक्रमेण तत्र अहमर्थप्रतिपाद्ये प्रकाशे विगलनम् इत्यस्य
महारत्न अर्धरत्नावलीकारेण अस्य एवं विधोऽर्थः कृतः। एकैकां पूजयेद् यो हि स हि सौभाग्यं परं लभेत् इति आहत्य सर्वेषाम् और सर्वेषु अंगीभूताः अंगभूतानां पंचदश नित्यानां अंगीभूतायाः महासर्वसुन्दर्याः आहत्य पूजनेन महत्सौभाग्यं भवति। एकैकायाः अपि न जगत्क्षोभः प्रजायते और अस्य एकैकस्याः अर्थात् अकारादि यद्वा ककारादि रूपेण हकारादि रूप प्रायशः ये पंचमहाभूता भूत और तेषां गुणपरगः अर्थः आदिविद्या संप्रदाये स्वीक्रियते। तो आदिविद्या हकार सकार इत्यादीनां ज्ञानमात्रेणैव जगत्क्षोभः प्रजायते और एतेषां महादिव्याः स्वात्माभेदेन दर्शनेन भवति स्वात्माभेदेन भवति स्वरूपतया वैवश्यं विगलनम्। ये तावता पंचदश नित्यानाम् उल्लेखः। तदनन्तरं नित्यानां मन्त्रान्ननूत्य चक्रस्य चक्रराजस्य निरूपणम् अग्रे भवति। शक्तिमित्यादि एकादश सूत्रैः त्रैपुरस्य चक्रराजस्य कर्णिका प्रस्तारक्रमो लिख्यते। शक्त्या शक्तिं विनिर्भित्य तो एक स्वाभिमुखत्रिकोण परम्परायाः शक्तिसंज्ञाकम्। यत् त्रिकोणं यद् आभिमुखं भवति ये भवति अधोमुखं त्रिकोणं भवति शक्तिः ऊर्ध्वमुखं भवति शिवः और विपरीतायाः वह्निसंज्ञातं शिव वह्नि विपरीतम् अधोमुखं भवति ऊर्ध्वमुखं भवति ऊर्ध्वमुखं भवति शक्तिः ऊर्ध्वमुखम् अधोमुखं भवति वह्नि। अन्यया शक्तिमत्यां विनिर्भित्य भेदितं कृत्वा अत्र हि त्रिकोणं लिखित्वा तस्य उपरि अन्यं त्रिकोणं लिखित्वा तस्य भेदनं कृत्वा अयमर्थः प्रथमम् आत्माभिमुखां समत्रिरेखां सृष्टिप्रधानाम् एकां शक्तिं विधाय एक सृष्टि स्वात्माभिमुखं त्रिकोणं लिखि तदनन्तरं पुनर्भूतभागीकृतया तस्य अपरः भूतभागीकृत्य द्वितीयं पुनर्भूतभागीकृत्य विमर्शाख्ययाः तस्याः शक्ति पूर्वतः पाण्यंशं परित्यज्य पाण्यंशम् एक पाणिमात्रम् हस्तमात्रम् अंशं परित्यज्य समानन्तर प्राप्तवामांश पश्चिमदेशे दक्षिणोत्तररेखां विधाय तत्शक्ति स्वीकृतात्मानं द्विधा कृत्वा एकैकेन मानेन रेखाद्वयं पाय्यतो विष्कृष्य वन्यंशग्रतिकोण प्रथमशक्त्यग्र प्रदेशात् बहिः पूर्व परित्यक्तमानदेशे अग्रम देशे अग्रम यथा भवति तथा द्वितीयया शक्त्या प्रथमश्रितां शक्तिं विनिर्भित्य भूयो वह्निपुरेण ते सम्पुटीकृत्य भूयः पुनः वह्निपुरेण ऊर्ध्वमुखेन शिवपरमार्थेन संहृतिप्रधानेन प्रकाशाख्येन त्रिकोणेन ते पूर्वप्रसूते शक्ति सम्पुटीकृत्य नवयोनिचक्रं यथा सम्पद्यते तथा कृते। अद्य आदौ एकं त्रिकोणं निर्मीयताम् तस्मिन् ये वैट् बोर्ड् वर्तते ये बहुधा ये द्रष्टुं शक्यते वैट् बोर्ड् जी पल्ली जी No, para mí que no.
न दृश्यते न स्क्रीन मध्ये किमपि न दृश्यते। भवान् चित्रं प्रदर्श्यते। इदानीम् आगतः नागच्छति, तत्र वैट् बोर्ड् नागच्छति। ध्वनि आगच्छति स्वामीचरण। हाँ जी, ध्वनि तो आगच्छति। ये अस्य अस्मिन् न दृश्यते। चित्रं न दृश्यते। अच्छा, ये अस्य इन्स्टालेशन् क्रियते तर्हि एव आगमिष्यति। भवतु सहैव ज्ञायताम्। एकं त्रिकोणं निर्मीयते अधोमुखं, स्वाभिमुखम् अधोमुखं। तस्य अभ्यन्तरे द्वितीयं त्रिकोणं, बहितः द्वितीयं त्रिकोणम् और एकः शिवकोणः, तस्य रेखां दत्वा और उपरि ऊर्ध्वमुखं शिवकोणं, तो शक्तिकोणं वह्निकोणं भवति ऊर्ध्वमुखम् और ये शक्तिकोणं भवति अधोमुखम्। मध्ये त्रिकोणं जायते और परितः अष्टकोणाः एवं भवति नवयोनिचक्रम्। प्रथमप्रसृतशक्त्यग्रसंश्लेषक्रमेण प्रथमचक्रस्य उपरिष्टात् द्वितीयशक्त्युदरे दक्षिणतो दक्षिणोत्तरतो रेखां तत्शक्ति सव्यापसव्य आश्रीद्वयाग्रावधि विकृष्य प्रसिद्धशक्तिद्वय सव्यापसव्य पार्श्वमर्मभेदेन प्रथमशक्ति पाश्चात्यरेखा पार्श्वदेशे पादोन द्वितीय शक्ति प्राग्योनिमाने कोणाग्रम यथा भवति तथा वह्निपुरेण शक्तिद्वयं सम्पुटीकुर्यात्। तो एवं भवति नवयोनिचक्र। अच्छा, एवं नवयोनिचक्रं संप्रदाय विहीनानां दुर्लभं गुरुभक्त्रात् संपन्नम्। नवयोनिचक्र निर्माण क्रमे अवयुक्तोक्तिः। नवयोनिचक्र निर्माणे वह्ने पुरद्वितयवासवयोनिमध्य संबंध वह्निवरुणेषु समाश्रिता श्री दैव्यर्जनाय मुनिभिर्विहितं पुरैव लोकेषु दुर्लभमिदं नवयोनिचक्रम्। वह्ने पुरद्वितय एक त्रिकोणम्, अधोमुख त्रिकोणम्, तदनन्तरं द्वितीयम् अधोमुख त्रिकोणम्, वासवयोनिमध्याः, तदनन्तरं वासवयोनि वासवः भवति शक्तिः, वासवः एकं त्रिकोणं, तदनन्तरं सम्बद्धवह्निः वरुणैश्च समाश्रिता श्रीः देव्यार्चनाय मुनिभिर्विहितं पुरैव लोके। एवं भवति प्रथमयोनि त्रिकोणं, द्वितीय अष्टकोणं, तृतीयं भवति अन्तर्दशारः, चतुर्थः बहिर्दशारः, पंचमः घोडशारः, तदनन्तरम् अष्टार, तदनन्तरं घोडशार, तत्सर्वाग्रे भूपुरा। एवं नवयोनिचक्रं देव्याः अर्चनाय मुनिभिर्विहितं पुरैव लोके सुदुर्लभमिदम्। ये सुदुर्लभं नाम अस्य निर्माण विधिः येन केनापि सम्यक् अधिगन्तुं न शक्यते, महता भाग्येन प्राप्यते। नवचक्रयोनिचक्रं संप्रदाय विहीनानां सुदुर्लभं गुरुवक्त्रात् संपन्नम्। नवयोनिचक्र निर्माण क्रमे अभियुक्तोक्ति तत्र प्रोक्तम्। अर्धरत्नावलीकारे सर्वोर्था शक्ति विस्तार ये दधः अयमर्थः नवयोनिचक्रक्रमेण शक्तिद्वयं
वह्निपुरं त्रिकोणत्रयं भवति। तत्र सर्वत्र मध्ये ऊर्ध्वशक्तेः शक्त्या शक्तिम् इति सूत्रं वर्तते। अत्यत्र द्वितीया निर्दिष्ट शक्तेः रेखया तां दक्षिणोत्तर तत ऊर्ध्वस्थितायां शक्तिम् ऊर्ध्वं विस्तारयेत् क्रमात् पुनराद्यं वह्निचक्रमथो विस्तार्य सुन्दरी ग्रन्थिभेदक्रमेणैव शक्तिमाद्यं विभेदे तथा सर्वोर्ध्ववन्यन्तः शक्तिं विस्तारयेत् अथ। तो एकः सृष्टिक्रमेण तु व्याख्यातं स्थितिक्रमेण एकां रेखां दत्वा तस्य भागः कृत्वा तस्मिन् रेखा दत्वा मूलं तत्र अस्य विस्तारः क्रियते। एकैकस्य रेखायाः तान् आकर्ष्य दिक्षु दक्षिण और वामभागे आकृष्य तदनन्तरं संयोज्य एवं भवति स्थितिक्रमेण श्रीचक्रलेखनम्। अवश्य तदा सर्वोर्ध्ववह्नियन्तं शक्तिं विस्तारयेत् तथा वह्नेरन्तं कामादिचक्राधः शक्तिम् आदिचक्रस्य अधस्तात् शक्तिं वह्निना ऊर्ध्वं बिभेति। वह्निः भवति ऊर्ध्वमुखं त्रिकोणं, शक्तिर्भवति अधोमुखं त्रिकोणं। पुनः पूर्ववदेवाद्यां शक्तिं विस्तार्य भेदयेत्। ऊर्ध्ववह्निमधोवह्निं मध्यवह्नि विवर्जितं। तत्र ऊर्ध्ववह्नि मध्यवह्नि ऊर्ध्ववह्निः तत्र न कुर्यात्, विस्तार्य भेदयेत् शक्तिम् अधस्तात् आद्यवह्निना तस्य विस्तारं कुर्यात्। तदनन्तरम् एकैकस्मिन् पार्श्वे द्विरेखा इति कृत्वा चतुर्दशारः निर्मीयते। अच्छा जी, अस्य चक्रलेखनप्रकारम् आदौ मूले सम्पूर्णं पठित्वा तदनन्तरम् अस्य विमर्शनी और अर्धरत्नावलीं तत्र अध्येष्यामः। ततो मध्यादिशक्त्योर्ध्वशक्तिं विस्तारयेत् तथैव सम्पुटीकुर्यात् सर्वं चक्रं सुरेश्वरी तां च तेन महेशानि वह्निचक्रेण भेदयेत् ग्रन्थिभेदक्रमेणैव सर्वोर्ध्वं सर्वबाह्यतः तां च तेन महेशानि वह्निचक्रेण भेदयेत्। ग्रन्थिभेदक्रमेणैव सर्वोर्ध्वं सर्वबाह्यतः मध्योर्ध्वशक्तिपर्यन्तम् आदिशक्ति अवधिप्रिये मध्यशक्ति ऊर्ध्वशक्ति पर्यन्तम् आदिशक्ति पर्यन्तं तां शक्तिं भेदयेत्। मध्य ऊर्ध्वशक्ति पर्यन्तम् अवधिं तां शक्तिं भेदयेत्। ततो बाह्यस्थ शक्त्यन्तः शक्तिमूर्ध्वं विकास सर्वबाह्य शक्त्यन्तः ऊर्ध्वशक्तिं विकासयेत्। ऊर्ध्वशक्ति उपरि त्रिकोणं दत्वा और अस्य विकासः क्रियते। तथा विस्तारयेत् शक्तिम् आद्याम् अपि ऊर्ध्वमेश्वरी सर्वोर्ध्ववह्न्यधो वह्निपर्यन्तं वीरवन्दिते तदा विभेदयेत् वह्निचक्रं सर्वोर्ध्वसंस्थितम्। तथा एवमेव क्रमेण आद्यां शक्तिम् अपि ऊर्ध्वम् और ऊर्ध्ववह्नेः अधोवह्निपर्यन्तं तां शक्तिं विस्तारयेत् तया विभेदये वह्निचक्रं सर्वोर्ध्वसंस्थितं वह्निचक्रं तया विभेदये। सर्वोर्ध्वमन्यधो भागग्रन्थिपर्यन्ततः प्रिये तत्र विस्तार्य बाह्यशक्तिं तु सर्वाधस्ताद् विभेदयेत्। एवं यथा उपरि चक्रस्य भेदनं कृतं तदैव अधस्तनीयस्यापि भेदनं क्रियते। सर्वोर्ध्वमन्यधो भागग्रन्थिपर्यन्ततः प्रिये विस्तार्य बाह्यशक्तिं तु सर्वाधस्तद्विभेदयेत्। अनेन सूत्रेण किं भवति एतद् बाह्यगतं पत्रम् अस्य बहिरात् अष्टपद्मं समालिखे तद्बाह्यतोऽपि देवेशि षोडशारं तथैवत परिवेशं भूपुरं च। तो षोडशारं परिवेश केषाञ्चिदमति वलयत्रयं लिख्यते नवा लिख्यते चतुर्द्वारोपशोभितं भूपुरं लिखेत्। भूपुरस्य बहिः ततश्शक्तिरमहाचक्रं
तृतीयं तु हुताशनं, मध्यम स्थिति तृतीयं तु संहार। तद सृष्टिचक्रमः तृतीयं तु हुताशनं। प्रथम भूपुरम् और ये द्वितीयं किं भवति, षोडशारः अष्टारः भवति सृष्टिचक्रम्। तत्तु वस्तुतः प्रथमः भवति सृष्टिः, द्वितीयः भवति सृष्टिस्थितिः, तृतीय अष्टदलं भवति सृष्टिसंहारः, तृतीयं तु हुताशनं। मध्यम स्थिति तृतीयं, मध्यचक्रं भवति स्थितिचक्रम्। चतुर्दशारः स्थितिः सृष्टिः, बहिर्दशारः सृष्टिस्थितिः, बहिर्चरस्य स्थितिसृष्टिः स्थितिस्थितिः और अंतर्दशारः स्थितिसंहारः। एवं मध्यम स्थिति द्वितीयं तु संहार प्रथमं चयत्। और प्रथम चक्रम अर्थात वह्निचक्रम यत् सोमचक्रम भवति संहार चक्रम, अष्टारः भवति स्थिति संहार सृष्टिः, त्रिकोणं भवति संहार स्थितिः और बिंदुः भवति संहार संहारः। एवं श्रीचक्रस्य निर्माणं कस्य चक्रस्य का स्थितिः भवति तदत्र न मीमांसिकम्, अग्रे वक्ष्यति। तो तत्र डमरू न करणीयम् और लेखानां मध्ये कश्चित् ये भागरेखा द्वितयोर् मध्ये कश्चित् ये द्विबः तत्र न स्यात्। एवं स्थित चक्रनिर्माणं अनुद्य कस्मिन् चक्रे कस्मिन् त्रिकोणे का देवता भवति इत्यस्य निरूपणम् अग्रे वक्ष्यते। अच्छा जी, अस्य अर्थरत्नावलीकारमपि अस्य विस्तरः किं वर्तते? हाँ। अच्छा ये तो चलेगी हो। जो पंडित जी कृपा शंकर जी निर्देशन दिए पंडित जी, बहुत अधिकतम जी मम प्रतिदिनं कक्षा जी ये नीरज भारद्वाज जी, भारद्वाज महोदयेन श्रीचक्रलेखनं ज्ञायते। ये कदाचित् अत्रैव ज्ञापयिष्यामि कथं लेखनीयम्। अत्र विस्तरेण तत् न भवति, केवलं गुरुवक्त्रादेव ज्ञाते सति केवलम् एनम् अधीत्य एव श्रीचक्रनिर्माणं न ज्ञायते केनापि। यः श्रीचक्रनिर्माणम् एवं जानाति, गुरुक्रमात् जानन्ति, तेभ्यः एव ज्ञातुं शक्यते। अस्य विधानं वर्तते रामसलाई महाभागः, यः सुवर्णपटलोपरि सुवर्णपटले पटले सार्ध एकलक्षवारं श्रीचक्रं निर्माय संक्षेपेण अर्चनां कृत्वा पुनः प्रमृज्य पुनः श्रीचक्रं लिखित्वा एवं या सपादलक्षवारम् अस्य अनुष्ठानं करोति, श्रीचक्रलेखनस्य अभ्यासं करोति, स तु चक्रवर्ती जायते, सम्राट् भवति। यथा विस्तारेत शक्तिम आद्यामप्यूर्ध्वमीश्वरी सर्वोर्ध वन्यधो वह्निः पर्यन्तं वीरवन्दिते तया विभेदयेद वह्निचक्रं सर्वोर्ध संस्थितं
वीरवन्दिते इदन्ता कवलनप्रगल्भा वीराः ते वन्दिते वन्दिते तैः वन्दिते आत्मतत्त्वेन परामृष्टे। वीरवन्दिते अत्र वीराः इदन्ता कवलनप्रगल्भाः अर्थात् अहमर्थे निष्ठिताः ये अहमी ये इदन्तायाः प्रविलापनं कुर्वन्ति ते भवन्ति वीराः तेभ्यः वन्दिते आत्मतत्त्वेन परामृष्टे अर्थात् तान् हे वीरवन्दिते। अयमर्थः चक्रराजविन्यासकर्मे सर्वाद्याया शक्तिः प्रस्तारवशात् ऊर्ध्वतया स्थिता तस्याः शक्तेः पश्चिमरेखात्रयम् आश्रयं सव्यापसव्यरेखाद्वयं तन्मर्म द्वयभेदनक्रमेण सर्वोर्ध्ववन्यमर्मभेदः तत्र यत्र रेखानां सम्भिर्भवति तस्य भेदनक्रमेण सर्वोर्ध्ववन्यपर्यन्तं स्थितवन्यग्रप्रदेशाौ अधि ऊर्ध्वं विकृष्य तावत्पर्यन्तं विकृष्य पुनस् तिर्यक्तया सर्वोर्ध्ववन्यं विभेदयेत्। सर्वोर्ध्ववन्यदो भाग ग्रंथि पर्यंततः प्रिये विस्तार्य बाह्य शक्तिं तु सर्वाधस्तद्विभेते यथा उपरि त्रिकोणस्य उपरि भागे क्रियते तदैव अधः अधः त्रिकोणेपि एवमेव वेदः क्रियते भेदः क्रियते। अर्थरत्नावल्यां तु अयं श्लोकः ततः सृष्टिचक्रम् इति वक्ष्यमाणश्लोकोत्तरं व्याख्यातम्। ततोपि प्राचीनटीकायां तु यैव व्याख्यातः समन्तश्चेति समन्ततः चेति स एव पक्षः स्वीकृतो अस्माभिः। समन्तश्च इति पदं समीचीनं समन्ततः वा समीचीनम् आसमन्ततः असमन्त समीचीनं असमन्त समीचीनं संस्कृतम् आसमन्तश् असमन्तात् उच्यते एव। एतद् बाह्यगतं पत्रम् अष्टपत्रं समालिखे तदनन्तरं तद्बाह्यतोऽपि देवीः षोडशारम् इत्यादि सुस्पष्टमेव परिवेशपदेन वृत्तत्रयं लक्ष्यते। अर्थात् वृत्तत्रयम् अत्र लेखनं भवति। हयग्रीवसम्प्रदाये न लिख्यते, दक्षिणामूलीसम्प्रदाये लिख्यते अर्च्यतेऽपि च और कामराजसम्प्रदाये लिख्यते एव अर्च्यते न हि इति वृत्तत्रयस्य रहस्यम्। तदसृष्टिरमः चक्रं तृतीयं तु हुताशनं मध्यं स्थितिद्वयं तु संहार प्रथम सृष्टि संहारक्रमेण चक्राणाम् एवं विधा प्रथा भवति। ब्रह्माद्यष्टौ च तत्युक्तम् अनङ्गकुसुमात्मकं सृष्टिचक्रं तथा प्रोक्तं स्थितिचक्रं ततः परं तु ब्रह्माद्यष्टः तद्युक्तम् अनङ्गकुसुमात्मकं प्रथमचक्रे। अच्छा ये अस्य अन्यत्र अस्मात् कश्चित् श्लोकः उदाहरितम्। अस्य महाचक्रस्य एव स्कन्धत्रितयत्वे अभियुक्तोक्तिः। तो ये चक्रं कीदृशं भवति अस्य महात्म्यं किं प्रथमं चक्रं संहारसंज्ञम् इति यावत् अत्र प्रथमं नाम बाह्यतरं तद् एतदुक्तं भवति यथोक्तं त्रिभेदभिन्नं सृष्टिः संहारात्मकं सोम सूर्य वह्न्याधिष्ठात्रिकं शक्ति कामवाग्भव बीज प्रधानम ब्रह्म विष्णु रुद्रमयम्। तो सोम सूर्य वह्नि अधिष्ठात्रकम शक्ति काम वाग्भव बीज प्रदान तत्र शक्ति काम वाग्भव बीजानां ब्रह्म विष्णु रुद्रात्मकत्वं भंग्या सूच्यते। जाग्रत स्वप्न सुषुप्ति रूपम पृथिवी अंतरिक्षादि उपलक्षितम अकारो उकार मकार विग्रह तत्र मकारः आदौ मकार उकार अकार अकार उकार मकार विग्रहं प्रणवात्मकं तत्र ऋगादि शब्दराशुज्वलं क्रिया ज्ञान इच्छा अपरपर्यायं सत्वरजं तमस्वभावं सद्वदेवता सारं विश्वात्मकम् इदं त्रैगुणं महाचक्रम् इति अस्य महाचक्रस्य एव स्कन्धत्रितत्वे अभियुक्तोक्ते। एवं सृष्टि से संहार अस्य त्रैपुरम ही नाम अत्र त्रिदेवा ये भवतां पाठे त्रिवेद कृत विग्रहे त्रिगुणवृत्ति संचारिणी इति पाठः समीचीनं यद्वा त्रिवेद कृत विग्रहे
काचित् सुमातृकासु त्रिदेव कृत विग्रहे इति लिखितं, क्वचित् त्रिवेद कृत विग्रहे। त्रिदेव कृत विग्रहे त्रिगुणविद्य संचारिणी ऐ त्रिपुर सुंदरी त्रिजगदीश तुभ्यं नमः। अस्य महाचक्रस्यैव स्कन्धत्रितये अभियुक्तोक्तिः तत्र ब्राह्म्याद्यष्टौ च तद्युक्तम् अनङ्गकुसुमात्मकं सृष्टिचक्रं तथा प्रोक्तं स्थितिचक्रं तथा परं। तत्र एकदेशग्रहणं भवति। इन्द्रादिदिक्पालानां यद्वा अणिमादि सिद्धीनां प्रथमरेखायां, द्वितीये ब्रह्माद्यष्ट, तृतीये तद् मुद्राणां भवति। तेषु प्रामुख्यात् ब्राह्म्यादि सृष्टीनां तद्युक्तम् अनङ्गकुसुमात्मकं ब्रह्माद्यष्टकानाम् अनङ्गकुसुमादिभ्यः अत्र समन्वयः क्रियते। अथ पुनरिह लोपामुद्रा संप्रदाये विशेषोऽस्ति पूर्वं चतुराज्ञाकोशभूताम्। अस्माकं पाठः तु मूला चतुराज्ञाकोशमूलाम्। अत्र सृष्टिपदेन चतुराम्नाय रूपत्वं चक्रस्य लक्ष्यते। तदुक्तं संकेतपद्धत्यां पूर्वाम्नाय सृष्टिरूपस्थितिरूपस्तु दक्षिणः संहार पश्चिमो ज्ञेये अनाच्यस्तदुत्तरस्मृतः। एवं चतुराम्नाय रूपिणी अपि चतुराज्ञा कोशमूलम् श्री विद्या श्रुतिकोशमूलदलितम् इति दूरवास त्रिपुरमहिम्नस्तोत्रे श्रीचक्रम् एव श्रुतिकोशमूलम् इति लिखितम्। यदा इदानीं विश्वकोशः भवति तद्वत् सर्वासां श्रुतिमन्त्राणां तेषां पदानां वर्णाक्षराणां पदानां वाक्यानाम् अर्थानां तात्पर्यपर्यन्तानां अवस्थितिः श्रीचक्रे भवति। तत्र चतुर्दशारदशारद्वयम् इति त्रिदयं दक्षिणं स्थितिरूपं तत्र स्थितिः संहार इत्यस्मिन्नेव आम्नायत्रयं यद्वा आम्नायत चतुष्टयम् और समष्टिचक्रं भवति। पूर्वाम्नाये भवति सृष्टिचक्रं, पश्चिमाम्नाये भवति, दक्षिणाम्नाये भवति स्थितिचक्रं, संहारचक्रं भवति पश्चिमाम्नाये, समष्टिचक्रं भवति उत्तराम्नाये। और चतुराज्ञा इति पक्षे पंचस्रोतः इति पक्षे पंचमः ऊर्ध्वाम्नायः भवति तत्र अनाख्यः और अनुत्तराम्नाये भाषाक्रमः भवति। एवं चक्रस्य त्रिपंचीकरण समष्टि व्यष्ट्यात्मना षोडशात्मकत्वात् षोडशनित्यारूपत्वम् अधिगन्तव्यम्। तो एवं परमगुरुणा परमशिवेन उपदिष्टं यो जानाति स योग्यो भवति गुरुप्रसादता इति यदुक्तम् एतदुक्तं संकेतपद्धत्यां तुर्यात्मकं पंचयुतं योगिनी चक्रमण्डलं यो न जानाति समुक्तात्मा सोन्वयी देशिका। स यो जानाति समुक्ता। तुर्यात्मकं चक्रस्य तुर्यात्मकत्वं पंचयुतं पंचस्रोतः यद्वा पंचभिः युक्तं योगिनी चक्रमण्डलं योगिनीनां चक्रं तत्र संप्रदाय भेदेन क्वचित् वशिन्यादि योगिन्यः क्वचित् ब्राह्म्यादि योगिन्यः येषां चक्रान् अत्र रहस्याम्नाय पक्षे अनङ्गकुसुमादीनाम् अपि योगिनी इति पदेन क्वचित् निर्देशः भवति। अन्यत्र तु भवति प्रकट गुप्त गुप्ततर संप्रदाय कुलोत्तीर्ण निगर्भ रहस्य अतिरहस्य परात्परातिरहस्य योगिनीनाम् अत्र संकेतः भवति। शिष्टम अपि अभीष्टदम् इत्यर्थ शिष्ट शब्देन ईषद असमाप्ति सूचिता चक्रस्य। तदिदानीं दर्शयति सर्वोर्ध्वन्यधो भाग इति आरभ्य भयदयेदित्यन्तस्य अयमर्थः सर्वोर्ध्वन्यधो भाग इति सर्वचक्रस्य ऊर्ध्वभागे स्थितो यो वह्नि चक्रस्य सर्वोपरि यः वह्निः वह्नेरधोर्भागाद्ध प्रदेशे बाह्यशक्ति श्रेष्ठाश्रितया सव्यापसव्य परितः उभयतः स्थित वह्नि हृदय वह्निद्वय ग्रंथिपर्यंत स्थितिरेखाद्वयं वामतो अधो विस्तार्य सव्यभाग स्थितिरेखाद्वय मध्य अपि अधो विकृष्य एवं स्थिते सति रेखा चतुष्टयं भवति। रेखा चतुष्टयं भवति। तत्र बाह्यस्थिते रेखे बाह्यशक्त्यन्तर्गत रेखा सृष्टे भवतः ताभ्यां बाह्यशक्तिं भेदयेत
तु शब्दो विशेषाभिद्योतको भवति। पुनरपि तामेव शक्तिं प्रसिताश्रित स्थित श्लिष्टरेखाद्वयं तिर्यकप्रसाररूपेण प्रसार्य बाह्यशक्तिं भेदयेदिति। विस्तार्यं बाह्यशक्तिं तु सर्वाधस्तात् विभेदयेत इति एकमपि वाक्यं प्रयोजनद्वैविध्यवशात् भेदं कृत्वा योजनीयम्। विस्तार्य बाह्यशक्तिं भेदयेदिति चतुर्दशारचक्रस्य द्वादशार सम्पादना अवसरे इति यावत्। तु शब्देन पुनरपि सर्वाधस्तात् द्वादशारं सम्पाद्य सर्वाधस्तात् पुनः एक और द्वितीयः अपरे पार्श्वे एवं आहत्य चतुर्दशारचक्रं निष्पाद्यते। एवमेतन्महाचक्रं महात्रिपुररामयम्। अस्मिन् चक्रे यथा स्मदादेनं स्थूलं शरीरं भवति, मूर्तिस्ते जननी त्रिधाम घटिता स्थूलाति सूक्ष्मा परा वेदानां नहि गोचरा कथमपि प्राप्तुं तामाश्रय। मूर्तिः दिव्याः स्थूल शरीरं स्थूलं विग्रहादिकं सूक्ष्म शरीरं भवति श्रीचक्रात्मकम् और वासनामयं शरीरं भवति वासनामयं शरीरं भवति दिव्याः कारणं शरीरं तो एवं दिव्याः कारणशरीरम् अपि देव्याः महाचक्रं महाश्रीत्रिपुरामयं लेदनं द्रावणं शोभनं मोहनम् अत्र सर्वं यत्किमपि साधारणतया भवति तत्सर्वम् अस्मिन् चक्रेणैव अस्मिन् चक्रे निगृहीतं वर्तते। आकर्षणशक्ति मोहनं जम्भनं स्तम्भनं व्याधिदारिद्र्यशमनं सर्वदुर्नीतिनाशनं शांति पुष्टि धन आरोग्य मंत्रसिद्धि भोगः मोक्षः खेचरत्वं तत्सर्वम् अस्मिन् अस्य चक्रस्य परिशीलनेन प्राप्यते। सर्वरक्षाकरत्वं सर्वानन्दकरं सर्वकर्मकरं सर्वकार्यार्थसाधकं सर्वादेशकरं यद् आज्ञा इत्यादि आदेश अत्र आवेशकर इति पाठः समीचीनं। सर्वावेशकरं भगवत्या वा व्याप्तिः अनुसन्धानम् अनेनैव चक्रेण भवति। सर्वश्रेयस्करं सर्वमन्त्रमयं सर्वेऽपि सप्तकोटि महामन्त्राः अस्मिन् चक्रे निगृहीता भवन्ति। सर्वयोगेश्वरीमयि सर्वयोगानां यत् ऐश्वर्यं भवति तत्सर्वम् अस्मिन् चक्रे समाविष्टं। सर्वपीठमयं तत्र मातृका पीठरूपिणीं कापू जाओ पूका इत्यादि क्रमेण पूर्व पश्चिम उत्तरां दक्षिण इति आम्नाय भेदेन पीठानां चक्रस्य तत्तत् आम्नाय चक्राणां कापू जाओ इति संकेतानुसारी सर्वेषामेव पीठानां श्रीचक्रे समावेशः भवति। सर्वश्रेयस्करं परमम् अनुत्तमं सर्वमन्त्रमयं पूर्णाहंता सारत्वात्। मंत्राणां किं भवति मंत्राणां मातृकादेवी भवति अकारादि मकार निगृहीतं निःशेष शाब्दी आर्ति सृष्टिमय शाब्दी सृष्टि आर्ति सृष्टि च अकारादि अकारान्तेषु वर्णेषु निगृहीता भवति। अर्थात् अहमर्थे सर्वेषामेव मंत्राणां समावेशः जायते। अतएव पूर्णाहंता सारत्वात् सर्वमन्त्रमयं सर्वयोगेश्वरीमयं महाशक्त्यधिष्ठानत्वात् सर्वतत्त्वमयं देवी सर्व आज्ञानिलयं तथा सर्वतत्त्वमयं षट्त्रिंशत्तत्त्वानां तत्र चक्रे समावेशः भवति। सर्वासाम् आज्ञानां निलयः चतुराज्ञा इति पक्षः तत्त्वताम्नाय मंत्राणां वर्तते। गुरुशिष्य तत्र कर्णात् कर्णोपदेशेन शिष्टपरंपरया श्रुतिपरंपरया भवति चतुराज्ञा। प्रातः काले भवति पराया ब्राह्म मुहूर्ते परा देव्याः आज्ञा
और प्रान्न भवति ललिताम्बिकायाः आज्ञा अतः समाराधनस्य आज्ञा भवति मध्याह्ने भवति मातंगी सचिवेशान्याः पूजनस्य आज्ञा और निशीथे भवति तुरीयस्य दण्डनायिकायाः आज्ञा एवं भवति चतुराज्ञा यद्वा चतुर्संध्या श्री विद्योपासकानां प्रातः मध्याह्न सायं और तुरीय संध्या चतुराज्ञा चतुर्षु तुरीय संध्यायां चतुर्णां संध्यानाम् आज्ञा भवति चतुराज्ञा त्रयोमत्य सर्व बहुविधा अर्थाः उपासकेभ्यः योगिभ्यः क्रियते स्वाभीष्टम् अर्धम् आदाय परिशीलितव्यम् सर्वाज्ञानिलयं तथा सर्वार्थसंयुतं धर्मार्थकाममोक्षाणां तत्र धर्मार्थकाममोक्षाः सर्वादौ भवति मणिद्वीपस्य परितः भवति किं सुधासागरः सुरासागरः घृतसागरः और इक्षुसारसागरः तस्य अभ्यन्तरे भवति सुधासागरः तस्य अभ्यन्तरे किं भवति वृक्षाः कल्पवृक्षाः वाटिकाः भवन्ति षट् वाटिका षड् ऋतूनां तत्र निवासः भवति तस्य अभ्यन्तरे मणयः मणिमय गेहराजं भवति तस्य अभ्यन्तरे भवति वापिकाः तो तत्र वापिकानां पुरुषार्थः सागराः अर्थसंयुक्ताः धर्मार्थकाममोक्ष संयुक्ताः सर्वदेहमयं देवी सर्वतीर्थमयं पुनः सर्ववेदमयं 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 सर्व तत्र एकः वेदस्य राशिः वेदानां सर्वेषां वेदानाम् एकैकस्य मन्त्रस्य वा आहत्य त्रिविधो अर्थः स्थूलार्थः भवति वेद वेदाङ्गरीत्या पदवाक्य इत्यादि रीत्या तस्य अर्थनिश्चयः निघण्टु निरुक्त प्रसिद्धानां निघण्टु निरुक्तरीत्या अप्रसिद्धानां नैयुक्तिकानां यद्वा व्योत्पत्तिकानां व्याकरणादिरीत्या अर्थावगतिः भवति सूक्ष्मः अर्थः भवति अस्य सम्प्रदायक्रमात् तत्र योगेन अदृष्टेन वेदार्थः स्फुरति तस्य अनुष्ठानेन यथा सौन्दर्यलहर्याम् एकः मन्त्रः वर्तते रामस्वयमावागा जी संपदा गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरे पत्नीं पदमां हरसहचरीम् अद्रितनयां तुरीयाकापि त्वं दुरतिगमनिस्सीमो महिमा महामाया विश्वं भ्रमयसि परब्रह्म महेशे अस्य मन्त्रस्य अनुष्ठानेन वेदार्थः स्पष्टतरः प्रतिभाति जी जी तो दूषितः वेदार्थः यत् म्लेच्छादिभिः वेदाः पाखण्डदूषिता इति प्रसिद्धं पुराणादौ यः वेदार्थः पाखण्डादिभिः दूषितः तस्य यथार्थः कथं जानीयात् तत्र भवति अस्य अनुष्ठानेन आगमिकरीत्या अनुष्ठानादिभिः परावाचि पश्यन्ति मध्यमा इति क्रमे वाचि संज्ञा गिरामाहुर्देवीं द्रुहिणगृहिणोम् आगमविदः दैवीं गिरामाहुर्दैवीं द्रुहिणगृहिणो आगमविदः आगमवेत्तारः भगवती गिरामाहु वेदवाणीम् इति भवतीम् उपासते अनेन वेदस्य परार्थः भवति योगेन सूक्ष्मार्थः भवति उपासनया तमेव यमैवैष विभृणा किं वर्तते उतो तस्मै तन्वग्गुं विसस्रेजा एव पत्यौषधी सुवासाः उत पश्यन् न ददर्शवाचं किं वर्तते रामसुलाई जी संपदा उत त्वः पश्यन् न ददर्शवाचम् उत त्वः शृण्वन् न शृणोत्येनाम् जी जी उतत्तो अस्मै तन्मे विशस्य जाय प्रत्युषसी सुवासः उतो तस्मै तन्वग्गुं विसस्रे स्वात्मानम् आत्मानम् अनावृणोति वाग्देवता आत्मनः वास्तविकं यथार्थं तत्र वाग्देवता इति वाग्गवी ब्रह्मधेनुः तत् वाक्पर्यायः उतो तस्मै तन्वग्गुं विसस्रे अस्मै अर्थात शब्दार्थयोः उपासकाय शब्द ब्रह्मावच्छिन्नस्य चैतन्यस्य उपासकाय वाग्देवती स्वयं स्वात्मनः यथार्थं रूपम् आविष्करोत् जी
पतो तस्मित् तन्वगं विसस्रे जाये उपत्य औषधि सुवासाः। और परार्थः वेदस्य, ये एक मया छात्रावस्थायां कांची मठाधीश्वरस्य भवतः शेखरेन्द्र सरस्वती स्वामीचरणानां कश्चित् लेखात् मया एवम् अधिगतम्। वेदस्य परार्थः योगेन अदृष्टेन भवति। योगेन और पुण्येन सुकृतेन वैदिकानां मन्त्राणां परार्थः स्फुरति। तत्र अशङ्कः कल्पयत्यसौ गौडपदाचार्यवर्येण लिखितं, यः प्रणवार्थं सम्यक् जानाति आत्मज्ञः महात्मा वेदार्थं निर्विशङ्कः, यतो हि तस्य वेदार्थे कापि त्रुटिः केनापि संसाधनं न शक्यते। तद्भवति परार्थः, आध्यात्मिको अर्थः, पारमार्थिको अर्थः। तो सर्ववेदमयं वेदेषु यत् फलं तत् अत्र तस्मिन् श्रीचक्रे स्थूलार्थः और सूक्ष्मार्थः और परार्थः सर्वविधो अर्थः तस्मिन् तस्मिन् निष्ठं श्रीचक्रस्य श्रीचक्रे तीर्थमयं सकलव्रतमयं चैव सर्वामृतमयं तथा सर्वदुःखप्रशमनं सर्वशोकनिवारणं। श्रीचक्रं किं भवति? सर्वव्रतमयं कृच्छ चान्द्रायण और यत् वेदव्रतम् आरभ्य अग्नि तत्र वेदव्रतं समावर्तनम् अग्न्याधानं तदनन्तरं पुंसवये प्राजापत्यव्रतं तस्य अनन्तरं भवति महाव्रतं महदुक्तं तदनन्तरं भवति औपनिषद्व्रतं तदनन्तरं सर्वेषामेव व्रतानां श्रीचक्रे समाहारः जायते। सर्वव्रतमयं चैव सर्वामृतमयं तथा सर्व अमृतमयम् अर्थात मृत्युरूपम् अनिष्टम् अज्ञानं वा प्रमादं वा, प्रमादः अत्र संस्कृते वर्तते, प्रमादं वै मृत्युमहं ब्रवीमि। प्रमादः मृत्युः, तत्र प्रमादः नाम यः पादप्रसारिकायाः शेते यः शेते संवृतः तन्न प्रमादः ब्रह्मनिष्ठाया। स्वात्माभेदेन एकस्मिन्नपि क्षणे यदि स्वात्मब्रह्मनिष्ठायां प्रमादः जायते, तेन किं भवति? मरणधर्मः तत्र किम् अन्तः बहिष्करणेन तत्र तादात्माध्यासेन धर्मे देहादौ संघाते तादात्म्यं जायते, तेन भवति मृत्युः। सर्व अमृतमयम्। श्रीचक्रस्य परिशीलने दर्शनेनैव भक्त्या श्रीचक्र दर्शनं भवति। महज्योतिष्टोम सदृश ज्योतिष्टोम फलं भवति सुगन्धिना सुगन्धद्रव्येण श्रीचक्रस्य लेपनेनैव ज्योतिष्टोम यज्ञस्य फलं प्राप्यते। तो अत्र अर्धपादशङ्का नास्ति। अमृतमयम्, अमृतं तत्तन्मृत्युरूपम्, अनिष्टं मृत्युरूपम्, इष्टम् अमृतरूपं तद्भवति। अतीव इष्टं नाम सर्वेभ्यः अभीष्टत्वात् निरतिशय प्रेमास्पदत्वात् वर्णीयत्वात् श्रीचक्रं भवति अमृतमयं। सर्वदुःखप्रशमनं त्रिविधतापानां शोकानाम् अपि प्रशमनं श्रीचक्रं भवति। सर्वशोकनिवारणं। तो सोऽहं भगवो शोचामि, सोऽहं भगवः शोचामि इति नारदवाक्यं वर्तते। नारद छान्दोग्ये नारदः सनत्कुमाराणां पुरतः उपसन्नः, अहं मन्त्रविदेव सर्वं ऋग्यजुः इत्यादिकं सर्वं जानामि, किन्तु श्रुतं मया श्रुतं यत् तरति शोकम् आत्मवित्। तो भगवन् आत्मज्ञानं दत्त्वा अहं शोकस्य परम्पारं तारयतु। तो यस्याः ब्रह्मविद्यात्मिकायाः स्थूलं शरीरम् अस्माभिः पुरा प्रतिपादितं, तस्याः एव सूक्ष्मशरीरं भवति श्रीचक्रम्। तरति शोकम् आत्मवित्। आत्मवेत् आत्म सा ब्रह्मविद्यात्मिका भगवती। केनोपनिषत् पठिता भगवती स तस्मिन्नेव आकाशे श्रियमाजगाम बहुशोभमानामुमां हैमवतीं सा एव ब्रह्मविद्यात्मिका भगवती। महत्त्रिपुरसुन्दरी भवति स्थूलविग्रहः, तस्याः एव सूक्ष्मविग्रहः भवति श्रीचक्रं। कारणविग्रहः भवति विद्या, मन्त्रः यद्वा वासना।
तो सर्वप्रथमं सर्वदुःखप्रशमनं सर्वशोकनिवारणं सर्वशोकनिवारणं ब्रह्मज्ञाने पर्यवसेयत्वात् आत्मज्ञानस्य प्रापकत्वात् श्रीचक्रं भवति सर्व केषाञ्चित् मते त्वं पदार्थशोधनं भवति श्रीचक्रस्य तत्र कामेश्वर प्रकाशात्मा श्रीद्विषस्तत्र देवता ज्ञाते द्वं श्रीगुरुवक्त्राभुजात् कृता पूजा महाफला कामेश्वर प्रकाशात्मा कामेश्वर भगवान प्रकाशात्मा तत्पद लक्ष्यार्थ कामेश्वरी भगवती त्रिकोणे त्रिकोणे स्थिता कामेश्वरी भगवती विमर्शात्मिका त्वं पदार्थस्य लक्ष्यात्मिका उभयोः ऐक्यं भवति विद्याया सर्वानंदमयी चक्रे कामेश्वरी कामेश्वर त्वं पदार्थ तत्पदार्थ अनयोः किं भवति तत्र उपाधि उभयत्र उपाधि प्रहाणेन तत्र उभयत्र उपाधि प्रमाणेन सर्वानंदमय ब्रह्मानंदं जन्यते तद्भवति सर्वानंद ब्रह्मानंदमयः तत्सर्वानंदमय किन्तु स्थूलदेहम् अत्र चक्रस्य स्वशरीरे च ऐक्यं स्थूलशरीरं भवति अष्टदलपर्यन्तं सूक्ष्मशरीरं स्थूलशरीरं स्थूलशरीरं द्वितीयं भवति प्राणात्मकं चक्रं नाड़ी प्राण और वैश्वानर जठराग्नि पर्यन्तं तो अस्य सूक्ष्मचक्रं भवति तो एतेषां शोधनेन नाड़ीशोधनेन आदौ करपादादि शिष्टाचारेण और इंद्रिय किं भवति इंद्रिय चापल्यादिकं विहाय अवहितकरणेन्द्रिय संचारवान् भवति प्रथमचक्रस्य आवरणस्य अर्जनेन द्वितीया चक्रणेन नाडीनां शुद्धिर्भवति प्राणानाम् आयमनं भवति जठराग्निः अर्थात ज्ञानाग्निः उत्दीप्यते तृतीय बुद्धिचक्रस्य मात्रकानां शोधनं भवति परापश्यन्ति इत्यादि अवस्थानां परिचयः भवति तदनन्तरं भवति बिन्दुचक्रे त्वं पदार्थस्य विवेकः त्वं पदार्थस्य विवेकी जाते तदनन्तरं गुरोः ज्ञातेतुं गुरुवक्त्राभ्यात् कृता पूजा महाफला उभयोः ऐक्यं भवति सर्वानन्दमयी चक्रे तो चक्रस्य किं भवति सर्वशोकनिवारणम् और ये प्रसक्तानुप्रसक्त्या अत्र आगतः तो एवं त्वं पदार्थ विवेकाय अपि श्रीचक्रस्य परिशीलनं क्रियते योगी त्रिकोणबिन्दुपर्यन्तं त्वं पदार्थः तत्पदार्थेन ऐक्यविमर्शः भवति सर्वानन्दमयी सर्वोन्मादकरं देवी सर्वाह्लादनकारणं कारकं सर्वोन्मादनं भवति विभ्रमः लोकोत्तरो विलासः उन्मादः यदा महानन्दहेतुत्वात् उन्माद तत्र उन्मादः भवति विभ्रमः यस्मिन् उन्माद आह्लादित्यनयोर् अयमेव भेदः उन्मादेन उन्मादे स्वात्मविश्रान्तिर्भवति अनवहित कर्णेन्द्रियाणां वृत्तीनां क्षिप्त विक्षिप्त और मूढ़ भूमिकासु भवति उन्मादः ता एव वृत्तयः इदानीम् एकाग्र निरुद्ध भूमिकां प्राप्नुवन्ति तदानीं ह्लादः जन्यते यदा लोकाः ह्लादा हृदयैव निमज्ज्यामृतमयि दधत्यन्तस्तत्त्वं किमवियमिनः तत्किल भवति सर्वाह्लादनकारकं ह्लादः भवति ऐकाग्रतायाः परिणामः उन्मादः भवति विक्षेप प्रसक्तः सर्वदौर्भाग्यप्रशमनं दौर्भाग्यम् अस्पृहणीयता तद् प्रकारं भवति सर्वानन्दप्राप्तिः और सर्वानर्थनिवृत्तिः अनर्थः भवति दौर्भाग्यं तच्च श्रीचक्रस्य परिशीलनेन नाम दर्शनेन भक्त्या श्रीचक्रदर्शनेन यद्वा तत्र पूजनेन और श्रीचक्रस्य चिन्तनेन श्रीचक्र भावनोपनिषद्रीत्या स्वशरीरस्य अवयवेषु श्रीचक्रं विभाव्य तद्रीत्या अनुसन्धानेन विमर्शेन तद्भवति दौर्भाग्यानां शमनं विघ्नानां निवारणार्थं ये विघ्ननिवारणार्थं तत्रापि इहापि कोपनिखानकं भवति तत्र लिखितं सूत्रकारेण टीकाकारेण अपि ललितोपास्ति विघ्न प्रत्युह निवारणाय गाणनायिकीं पद्धतिम् आश्रयेत तो गाणनायिकीं पद्धतिमेव
तावत् चिराय नाश्रयेत, केवलं विघ्नानि एव तावत् न उत्सादयेत, किन्तु विघ्नानां तत् केवलं विघ्नानां निवारणं यावत् अनुष्ठानं भवति यावत् कालं तावत् विघ्नेभ्यः पराभवः न भवेत् इति यावत् विघ्नानां निराकरणं कुर्यात्। केचित् तु विघ्नः प्रस्तुतहन्ता, अत्र अन्तरायाः भवन्ति, अन्तराया एव विघ्नः इति अत्र प्रोक्तम्। सर्वविघ्ननिवारणं विघ्नानां निवृत्त्यर्थम् अन्यत् किमपि भूतोत्सादनम् एव तावत् यावदायु न कुर्यात्। श्रीचक्रार्जनं कुर्वतः एव विघ्नानां निवारणं भवति। कथं भवति? कूपनिखानकन्यायेन। सर्वसिद्धिकरं चक्रं, तत्र सर्वापि अणिमादिसिद्धयः श्रीचक्रे अनुस्यूता भवन्ति। प्रथमावर्णे अणिमा, द्वितीयावर्णे लघिमा, तृतीयावर्णे गरिमा। न गरिमा प्रथमा लघिमा गरिमा, चतुर्थावर्णे ईशित्व, पंचमावर्णे बहिर्दशारे ईशित्व वशित्व, अंतरदशारे प्राकाम्य और अष्टारे भुक्ति और त्रिकोणे इच्छा और बिंदु चक्रे प्राप्ति सिद्धि। और अस्मिन् अतोपि अनुत्तरे भवति नियतिः तत्र सर्वसिद्धयः। तो सर्वसिद्धिकरं चक्रम, सर्वे ये केवल सिद्धि मात्रे ये सिद्धि निच्छन्ति यदवा सिद्धिपदेन कैश्चित् व्याख्यात्रिभिः, सिद्धिपदेन कैश्चित् व्याख्यात्रिभिः सिद्धिपदेन अष्टैश्वर्याणां ग्रहणं क्रियते। तो सर्वसिद्धिप्रदम् अर्थात् अणिमादीनां सर्वाशा परिपूज्य सर्वसिद्धिकरं चक्रम, तत् नावतः एव सर्वसिद्धिकरचक्रं भवति। सर्वाशा परिपूरकं, सर्वाणाम् आशानां पूरकत्वात् षोडशदले सर्वाशा परिपूरकचक्रं भवति। रौद्राविचारकोदण्ड परमन्त्रौघभक्षणम्। श्रीचक्रोपासकस्योपरि यदि कश्चित् रौद्र अविचारादिकं कुर्वन्ति, कृत्याप्रयोगादिकं कुर्वन्ति, तस्य कृते कोदण्डः धनुष्सदृशः तेषां रौद्राभिचारम् अविचारं निवर्त्य तेषाम् उपरि एव तेषां निपातनं भवति श्रीचक्रस्य दर्शनेन। अविचार रौद्राविचार कोदण्ड परमन्त्रौघभक्षणं। परमन्त्रा भवन्ति श्रीविद्याक्रमबहिर्भूता ये मन्त्राः, तेषां तेऽपि अस्मिन् प्रविलीयन्ते। यथा देव्याः संग्रामेषु अपि देव्याः सर्वापि असुरेण प्रहृताः सर्वेपि अस्त्राः शस्त्रास्त्राणि भगवत्याः भक्ष्यन्ते, मुखे प्रविलाप्यन्ते। एवमेव रौद्राविचार कोदण्डः और तत्र कोदण्ड हेतवः ये अविचारिका हिंसितारः और क्रोधा क्रूरा, ते सर्वे श्रीचक्रं वीक्ष्य सर्वे प्रलयं तेषां प्रलयं ते प्रविलीयन्ते। परसिद्ध्याकर्षणं, परेषां सिद्धीनाम् आकर्षणं भवति, परेषाम् आज्ञायाः आकर्षणं भवति। यदा केचन केनचित् विटेन आज्ञप्तः भीतभीषितः त्रासितः तस्य आज्ञा वशवर्तिनः जायन्ते, ततः निस्तरः अपि श्रीचक्रेण भवति। पराज्ञायाः आकर्षणम्। पराज्ञा केषाञ्चित् मते अभेद ज्ञान व्यतिरिक्ते ये केचन प्ररोचिता निष्ठापिता वा तच्च पराज्ञा भवति। परसैन्यस्तम्भनकरं, शत्रुपक्षस्य सेनाया स्तम्भनं भवति। परविज्ञानमोहनं, परेषां विज्ञानेन तैव विज्ञातारः मुग्धाः भवन्ति। परचक्रस्तम्भनकरं, श्रीचक्रव्यतिरिक्तानां चक्राणाम् उपासकानां चक्राणां स्तम्भनं भवति। शस्त्राणां स्तम्भनं भवति। महाचमत्कारकरं, महाबुद्धिप्रवर्तकम्। अनेक यथा अनेडमूकानमपि हस्तमस्तकसंयोगात् सारस्वताद्यावेशकरम् इत्यर्थः। चमत्कार महाबुद्धि अभ्युत्पन्नानामपि वेदशास्त्र आदि उपन्यासकरम्। ऐ इति व्याहृतं, येनाकूतवशादपि अवरदे बिन्दुं विनाप्यक्षरं, तस्यापि बिन्दुं विनाप्यक्षरम्।
किं वर्तते तस्य महाबुद्धिप्रवर्तकम् अव्युत्पन्नानामपि वेदादि उपन्यास वेदशास्त्रादि उपन्यासकरम् ये दृष्ट्वा सम्भ्रमकारि वस्तु सहसा ऐ ऐ इति व्याहृतं येनाकूतवशादपीह वरदे बिन्दुं विनाप्यक्षरम् येनाकूतवसादपीह वरदे बिन्दुं विनाप्यक्ष तस्यापि ध्रुवमेव देवी तरसा जाति तवानुग्रहे वाचः सूक्तिसुधा रसद्रवमुजो निर्यान्ति वक्त्राम्भोजा यः भगवत्याः बीजाक्षरं सम्यक् उच्चारणेऽपि असमर्थः यदि बिन्दुं विनापि अक्षरं विनापि यः असम्यक् उच्चारणं करोति तस्यापि तव अनुग्रहे जाते ईदृशी विदुषाम् उचिता तस्य किं वर्तते तेषां भारति भारती सुरसरित कल्लोललोलोल तेषां मुखारविन्दात् भारती स कल्लोललोलोर्मिवत् वाचां प्रवाहः निस्सरति एवं भवति महाबुद्धिप्रवर्तक महावाणीकरम् अशिक्षितैक पदप्रत्यय एवं श्रीचक्रस्य उपासनाया एवं भवति महावाणीकरम् अशिक्षितैक पदप्रयोगनिपुणाम् अपि ये अशिक्षिताः धूलि पांसुल अशिक्षिताः नाम ये अक्षरवित्रासः निरक्षरवित्रासः निरक्षराः सन्ति तेषाम् अशिक्षितानाम् एकपदप्रयोगनिपुणानाम् अपि ये एकपदे पदस्यापि सम्यक् प्रयोगं ये न जानन्ति तेषामपि कर्तृता करं भवति तत्प्रसिद्धं कालिदासादिप्रसङ्गे महासौभाग्यं सर्वस्पृहणीयताया महाज्वरोऽपि अभिचारादिकृता महाज्वरः महामृत्युः कालप्राप्त महामृत्युः अपि अनेन निष्पद्यते कथं निष्पद्यते तत्रागमेषु अस्माभिः बहुवारम् अधीतम् अध्यापितं च यत् तत्र कालस्य वज्जनं भवति उन्मनीमात्रायां समन्यां भवति सहस्रसङ्ख्याका पाशजालाः तेन बद्धः जीवः भवति सकृदपि छिन्ने पाशे स तु कालातीतः भवति कालस्य तत्र व्याप्तिः न भवति महाभयं देहप्रमात्रता एव महाभयं परिचिन्नित्व किं संकोचादि किञ्चित् कत्व कदाचित् कत्व तद्भवति महाभयं भयहेतु तदुक्तं क्षेमेन्द्रेण गीता निष्यन्दे तावदव्याघ्रभयं नृपालभयं वेतालकृत्याभयं शून्यारण्यभयं महाशनिभयं दुःस्वप्नशङ्काभयं वातोत्पातभयं गृहज्वरभयं क्षुब्धाब्धिवेलाभयं वैराग्येन तावदेव गलितो कायाभिमानप्रमः इस सर्वं भीतिः अभयं वै जनक प्राप्नोति प्राप्तोसि इति याज्ञवल्क्यः सर्वं ब्रह्मज्ञानं तस्मै जनकाय ब्रह्मज्ञानम् उपदिश्य किं कथयति हे जनक त्वम् अभयं प्राप्नोसि भयं द्वितीयाभिनिवेशतः स्यात् प्रथमवारं यदानीं हिरण्यगर्भः भगवान् ब्रह्मणः भगवतः विष्णोः नाभिकमलात् समुद्भूतः स तु भीतः तदनन्तरं तस्य विवेकः जागर्ति स एवं विचारितवान् इदानीम् अहमेव अस्मि व्यतिरिक्तं किमपि नास्ति कस्मान्नु विभेमि इति द्वितीयाद्वै वयं भवति अज्ञानप्रसक्तं भयं ब्रह्मज्ञानेन न विभेति कुतश्चन ब्रह्मज्ञानी कमपि न विप्यते तो यावत् कायाभिमानः शरीराभिमानं यावत् भवति तावत् शरीरसम्बन्धी भ्रमः भयं भवति वैराग्येण न यावतीव वैराग्यमेवावयं यावत् कायाभिमानभ्रमः देहाभिमानभ्रमः यावत् वैराग्येण न विगलति नापगच्छति तावदेव व्याघ्रभयं नृपालभयं वेतालभयं शून्य आरण्यभयं महाशनिभयं अशनि वज्रपात दुःस्वप्नशङ्काभयं वातोत्पातभयं ग्रहज्वरभयं शुद्ध अवधिवेलाभयं सर्वविधं भयं तावदेव भवति यावत् देहाभिमानं न निवर्तते देहाभिमानपाशेन चिरं बद्धोऽसि पुत्रः
नाहं कर्तीति विश्वासामृतं पीत्वा सुखी भव। याज्ञवल्क्यः तत्र जनकाय भगवान् अष्टावक्रः उपदिशति। तो ये भीति ही परचक्र अभयम महाभय विनाशनम। एक भय नाम साधारण सर्प वृश्चिक लूता और शत्रु इत्यादि भयम, साधारण भयम। महाभयम देह प्रमात्रता, ततोपि महाभयम जन मृत्यु भयम। जन्म मृत्यु भीतिरेव महाभय। किन्तु जनाः सर्वो जनाः ये क्षुद्रेण भयेन संतप्ताः वित्रस्ताः भवन्ति। अतः जन्ममृत्युभीतिः केषाञ्चित् विवेकवतां भवति, किन्तु महाभयं भवति जन्ममृत्युभयं। महावश्यकरं देवी महावेदकरं परं वस्य कृते राजवश्यादिकम् अपि अनेन राजानः अपि श्रीचक्रस्य उपासकं श्रीचक्रस्य परिशीलन विदुराजानः केवलं ते पार्थिवाः सन्ति। आशिष्टः दृढिष्ठ आशिष्टः किं भवति वशिष्ठः दृढिष्ठ आशिष्टः बलिष्ठः अध्यायकः। एक मनुष्याणां यावत् चक्रवर्ती सम्राट् यावत् तस्य यावत् आनन्दं तावदेक परिमिताः ततोपि अधिकं राजानः इच्छन्ति। अत एव ततोपि अधिकं परमानन्दं स्वात्मानंद लवीभूत ब्रह्माद्यानंद संततिः आत्मनः संततिः ब्रह्मादिनां ब्रह्माणम् आरभ्य और एक कस्य मनुष्याणाम् एक मनुष्य आनंद पर्यन्तानां सर्वेषामेव आनन्दं भगवत्याः ब्रह्मानन्दमय्याः एक आनन्दस्य लवेन लवीभूता। ते सर्वे यत्किञ्चित् पर्यवसिता। तो तद्भवति राजानः अपि तादृशम् आनन्दं स्पृहयन्ति। अत एव अस्य चक्रस्य पिपासिनः राजभिरीड्यते। महावेदकरं पर्वतादीनाम् अपि वेदः इति तु अर्थरत्नावलीकारः। महावेदकरः भवति वेदः कारुण्यतो भवति साम्भव वेददीक्षा। यतः आत्मनः शाम्भवावेशेन अकिञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधतः उत्पद्यते य आवेश शाम्भव सौदारत। शाम्भव आवेश जननम् एव महावेदः। अत्र महावेदकरं परम् इति अस्माकम् अर्थः। अत्र अर्धरत्नावली कारमते तु महावेदकर पर्वतादीनामपि वेदः। पर्वतान् भित्त्वा अस्य साधकः अणिमादि सिद्धिन् अवाप्य पर्वतादीनां पाषाणादीनाम् अपि परम्पारं प्राप्तुं शक्नोति। महापुरुषोऽवतारः साधकेन्द्रे प्रविष्टे द्वारवतीन्द्रप्रस्थमधरादिकृष्णाभिगमे यदा यदा वा देवदारुवनादिषु परमेश्वर प्रवेशे किं भवति महापुरुषोऽवकरम्। ओ भावी भवता भागवतं पठ्यते ना कौन न पठ्यते? और भवता जी नीरज भारद्वाज जी, डॉक्टर नीरज भारद्वाज जी मनुष्य हुए जी गुरुदेव। भागवतं पठ्यते अभ्यस्यते? जी जी ये श्लोकः स्मर्यते स उच्चकाशे धवलोदरोदरो दामोदरस्यादर्शोणशोणिमा। नहीं निदान न स्मर्यते। पुरक्षोभकरः भवति यदानीं भगवान् श्रीकृष्णः द्वारावत्यां प्राप्नोति, द्वारावतीं प्राप्नोति, द्वारावत्यां नहीं द्वारावतीं प्राप्नोति। स उच्चकाशे धवलो भगवतः पाञ्चजन्यं भगवतः करकमलयोः एवं शोभायमानं भवति यथा हंसः यथाब्जहंसः यथाब्जखण्डे कलहंसनिस्वनः सद्दाधमायमानः करगञ्जसम्। अस्य महापुरक्षोभकरं कथं भवति? स उच्चकाशे धवलोदरोदरो दामोदरस्यादर्शोणशोणिमा दाधमायमानः करकञ्जसम्पुटे दाधमायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहंस उत्स्वनः। यदानीं भगवान् श्रीकृष्णः द्वारकायाम् आगच्छति तदानीं महता
दाधमायमानः यत् सा शङ्खं शङ्खध्वनिं करोति तेन शङ्खध्वनिना सर्वेऽपि द्वारिकावासिनः महिष्याः राजपुत्राः सर्वेऽपि भगवतः दर्शनार्थम् उत्कण्ठिताः तत्र समवेताः जायन्ते। एवं भवति महापुरक्षोभकरः द्वारावती इन्द्रप्रस्थ मथुरादिषु कृष्णाभिगमने यथा क्षोभः भवति तद् कथं भवति यतो हि कृष्णः भगवान् सर्वभूतान्तरात्मा देवदारुवनादिषु परमेश्वरप्रवेशे परमेश्वरः शिवः अच्छा ये महापुरक्षोभकवान् महासुख शुभप्रदम् महासुखं महासुखं भवति अकृत्रिमहं परामर्शः संकुचिताहं परामर्शः भवति मर्त्यं यदल्पं तन्मर्त्यं यो वै भूमा तत्सुखं तो भूमा एव महासुखं महासुखप्रदं महापुरक्षोभकरं महासुखशुभप्रदम् अत्र अनेन विच्छेदः कृतं बृहद्नावरीकालेन महासुखम् अकृत्रिमहं परामर्शः महाशुभं विश्वदेहि विलयः महासुखशुभप्रदं महासुखरूपशुभं ददातीति महाशुभप्रदं विच्छेदपक्षे महासुखम् अकृत्रिमहं परामर्शः महाशुभं विश्वदेहि विलयः महालक्ष्मीमयं देवी महामाङ्गल्यदायकं महालक्ष्मीमय तत्र महालक्ष्मी एनं चक्रम् आवरणान् व्याप्नोति सर्वत्र श्री एव तत्र वरीवर्ति अतएव महालक्ष्मी शिवशक्तिसामरस्य रूपं महाविकासमयमित्यर्थः महामाङ्गल्यदायकं महामाङ्गल्यम् अष्टमाङ्गल्यं भवति द्वैतग्रामधिक्कारः महामाङ्गल्यं मङ्गलं मङ्गलेभ्योऽपि पावनेभ्योऽपि पावनं तत्र भगवतः नामस्मरणम् अपि अष्टारचक्रे वैष्णवदर्शनं भवति तत्र अष्टारचक्रे वैष्णवदर्शे भगवतः परममाङ्गल्यास्पदं परमप्रेमास्पदं ईदृशय वरेण्यं भगवतः रूपम् आविर्भवति तच्च ये यस्य यादृशी वासना स्यात् तत्तच्चक्रतादात्म्येन तेन तदैव प्राप्यते तत्र महामाङ्गल्यदायक महामाङ्गल्यं द्वैतग्रामधिक्कारः अमङ्गलं भवति द्वैतं द्वैतमूलमहो दुःखं नान्यत् तस्यास्ति भेषजं द्वैतमूलं महद्दुःखम् अद्वैतं तस्य दुःखस्य धिक्कारः द्वैतग्रामस्य धिक्कारः महामाङ्गल्यं महाप्रभावसंयुक्तं महापातकनाशनं महाप्रभावसंयुक्तम् अर्थात् सदाशिवादिकं यद्बलं महाप्रभावं देवस्यापि तथा किं वर्तते देवस्य विभवः प्रभावः भवति देवस्य स्वात्मभेदेन अभ्युपगमेन महापातकं शिवात्मभेदपरामर्शः महापातकं शिवात्मभेदपरामर्शः महापातकं भवति या देहे हम इति मतिः एकस्मिन् उपनिषदि योगवासिष्ठेऽपि लिखितं महापातकं भवति देहाभिमानम् एव महापातकम् आत्मनः कर्तृत्व भोक्तृत्व एव महापातकम् देहाभिमानं विना देहतादात्म्यं विना गुरुपत्नीगम हिरण्यस्तेय सुरापान ब्रह्महत्या इत्यादीनि न भवितुमर्हन्ति तैव देहाभिमानम् एव महापातकम् शिवात्मभेदपरामर्शः शिवात्म आत्मनः शिवेन भेदामर्शः एव महापातकम् तदुक्तं भट्टगङ्गाधरेण आत्मेश जगतां भेदं यो नरः कुरुते मतिः स महापातकी सत्यं पातकस्य महत्त्वतः यः आत्मनः ईश्वरस्य जगतः यः भेदं करोति अमतिः मतिहीनाः इदानीं केचन सन्ति भेदवादिनः तेषां मते जीवजीवयोः जीव ईश्वरयोः जीवजगतः मायाजीवयोः भेदः नित्यं तो कथं तेषां मते अमतिः अर्थात् तैः निर्विद्यातैः अभेदज्ञानं गुरुपरम्परातः न प्राप्तम् गुरुपरम्परातः अभेदज्ञानं न प्राप्तम् अतएव तेभ्यः
महापातकम् आत्मनः ईश्वरस्य जगतः भेदं कुर्वताम् अमति अर्थात् दुर्मतीनाम् एव महापातकम् इति पदं रूढि कथं पातकस्य महत्त्वतः तत्र पातकमेव निपात्यते नरकादिभ्यः इति धर्मशास्त्रिणः किन्तु अत्र अविद्याकामकर्मचक्रे नानायोनिषु दुःखसमुद्रे निपात्यन्ते अतैव महापातकम् किं बहुना चक्रराजवर्णनं कर्तुम् अशक्यं तो एतावता केवलं दिङ्मात्रम् एव क्रियते अथवा बहुने ज्ञातेन विभूतीनां परं तप अथवा किं मध्ये विष्टभ्य आमिदं जगत् एकादशमे द्वितीये दशमे अथवा किं ज्ञातेन किमेतेन तवार्जुन विष्टभ्यामिदं किं कांसेन एकांशेन विष्टभ्यामहं कृत्स्न एकांशेन स्थितः जगत् तत्र जगतः एकांशेन जगतः मयि स्थितिर्वर्तते एवमेव अस्मिन् एतावता यत्किमपि श्रीचक्रस्य माहात्म्यं मया प्रोक्तं तत् केवलं तस्य दिङ्मात्रं वर्तते और वस्तुतः वर्णनं चक्रराजस्य वर्णनं केनापि विधातुं न शक्यते एवमेतस्य चक्रस्य प्रभावो वर्णितुं मया न शक्यते महादेवी स्वयं शिवः पार्वत्यै एवं ज्ञापयति अस्य मयापि अहं सर्वज्ञः सन्नपि मया भवदीया अर्थात् देव्याः श्रीचक्रस्य महात्म्यं निरूपयितुं न शक्यते इति अद्य एतावता विरमिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासिने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासिने। अच्छा जी, नारायण। प्रणम्यन्ते स्वामी चरण प्रणते स्वामी चरण